श्रीगणेशाय नमः। प्राच्यां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीच्यां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीच्यां गणपः पातु ईशान्यामीशनन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च सङ्कटे घोरे सङ्ग्रामे मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीच्यां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीच्यां गणपः पातु ईशान्यामीशनन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च सङ्कटे घोरे सङ्ग्रामे मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीच्यां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीच्यां गणपः पातु ईशान्यामीशनन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च सङ्कटे घोरे सङ्ग्रामे मुच्यते भयात्। इति श्रीगणेशदुर्गस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। प्राच्यां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीच्यां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीच्यां गणपः पातु ईशान्यामीशनन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः। एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीच्यां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीच्यां गणपः पातु ईशान्यामीशनन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः। एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीच्यां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीच्यां गणपः पातु ईशान्यामीशनन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः। एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्रीगणेशदुर्गस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। प्राच्यां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीच्यां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीच्यां गणपः पातु ईशान्यामीशनन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च सङ्कटे घोरे सङ्ग्रामे मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीच्यां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीच्यां गणपः पातु ईशान्यामीशनन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च सङ्कटे घोरे सङ्ग्रामे मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बाश्चाग्नेयामग्नितेजस याम्यां लम्बोदरो रक्षैर्नैऋत्यां पार्वतीसुत। प्रतीच्यां वक्रतुण्डस्तु वायव्यां वरदः प्रभु उदीच्यां गणपः पातु ईशान्यामीशनन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यधस्तात् पापनाशनः एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः ज्वरे च सङ्कटे घोरे सङ्ग्रामे मुच्यते भयात्। इति श्री।